ॐ श्रीबालात्रिपुरसुन्दरी अष्टोत्तरशतनामावळिप्रारम्भः ॐ श्रीबालायै नमः ॐ श्रीमहादेव्यै नमः ॐ श्रीमत्पञ्चासनेश्वर्यै नमः ॐ शिववामाङ्गसम्भूतायै नमः ॐ शिवमानसहंसिन्यै नमः ॐ त्रिस्थायै नमः ॐ त्रिनेत्रायै नमः ॐ त्रिगुणायै नमः ॐ त्रिमूर्तिवशवर्तिन्यै नमः ॐ त्रिजन्मपापसंहर्त्र्यै नमः ॐ त्र्यम्म्बककुटुम्बिन्यै नमः ॐ बालार्ककोटिसङ्काशायै नमः ॐ नीलालकलसत्कचायै नमः ॐ फालास्थ नमः ॐ लोलमौक्तिकनासिकायै नमः ॐ पूर्णचन्द्रननायै नमः ॐ स्वर्णताटङ्कशोभितायै नमः ॐ हरिणीनेत्रसाकारकरुणापूर्णलोचनायै नमः ॐ दाडिमीबीजरदनायै नमः ॐ बिम्बोष्ठ्यै नमः ॐ मन्दहासिन्यै नमः ॐ शङ्खग्रीवायै नमः ॐ चतुर्हस्तायै नमः ॐ कुचपङ्कजकुड्मलायै नमः ॐ ग्रैवयाङ्गतमाङ्गल्यशूत्रशोभितकन्धराय नमः ॐ वटपत्रोदरायै नमः ॐ निर्मलायै नमः ॐ घनमण्डितायै नमः ॐ मन्दावलोकिन्यै नमः ॐ मध्यायै नमः ॐ कुसुम्भवदनोज्ज्वलायै नमः ॐ तप्तकाञ्चनकान्त्याध्यायै नमः ॐ हेमभूषितविग्रहायै नमः ॐ माणिक्यमुकुरादश्यजानुद्वयविराजितायै नमः ॐ कामतोणीरजघनायै नमः ॐ कामप्रेष्ठगतल्पगायै नमः ॐ रक्ताब्जपादयुगलायै नमः ॐ क्वणन्माणिक्यनूपुरायै नमः ॐ वासवादिदिशानाथपूजिताङ्घ्रिसरोरुहायै नमः ॐ वराभयस्फाटिकाक्षमालापुस्तकधारिण्यै नमः ॐ स्वर्णकङ्कणज्वालाभकराङ्गुष्ठविराजितायै नमः ॐ सर्वाभरणभूषाढ्यायै नमः ॐ सर्वायवसौन्दर्यै नमः ॐ ऐङ्काररूपायै नमः ॐ अङ्कार्यै नमः ॐ ऐश्वर्यफलदायिन्यै नमः ॐ क्लीङ्काररूपायै नमः ॐ क्लीङ्कार्यै नमः ॐ क्लुप्तब्रह्माण्डमण्डलायै नमः ॐ सौःकाररूपायै नमः ॐ सौःकार्यै नमः ॐ सौन्दर्यगुणसंयुतायै नमः ॐ सव्यदक्षिणसेवितायै नमः ॐ बिन्दुत्रिकोण षट्कोणवृत्ताष्टदलसंयुतायै नमः ॐ सत्यादिलोकपालान्तदेव्यावरणसंवृतायै नमः ॐ ॐड्याणपीठनिलयायै नमः ॐ ॐजस्तेजःस्वरूपिण्यै नमः ॐ अनङ्गपीठनिलयायै नमः ॐ कामितार्थफलप्रदायै नमः ॐ जालन्धरमहापीठायै नमः ॐ जानकीनाथसोदर्यै नमः ॐ पूर्णागिरिपीठगतायै नमः ॐ पूर्णायुः सुप्रदायिन्यै नमः ॐ मन्त्रमूर्त्यै नमः ॐ महायोगायै नमः ॐ महावेगायै नमः ॐ महाबलायै नमः ॐ महाबुद्ध्यै नमः ॐ महासिद्ध्यै नमः ॐ महादेवमनोहर्यै नमः ॐ कीर्तियुक्तायै नमः ॐ कीर्तिधरायै नमः ॐ कीर्तिदायै नमः ॐ कीर्तिवैभवायै नमः ॐ व्याधिशैलव्यूहव्रजायै नमः ॐ यमवृक्षकुटारिकायै नमः ॐ वरमूर्तिगृहनिवासाय नमः ॐ परमार्धस्वरूपिण्यै नमः ॐ कृपानिधये नमः ॐ कृपापूरायै नमः ॐ कृतार्थफलदायिन्यै नमः ॐ अष्टत्रिंशत्कलामूर्त्यै नमः ॐ चतुष्टिकलात्मिकायै नमः ॐ चतुरङ्गबलदात्र्यै नमः ॐ बिन्दुनादस्वरूपिण्यै नमः ॐ दशाब्दवयसोपेतायै नमः ॐ दिविपूज्यायै नमः ॐ शिवाभिधायै नमः ॐ अगमारण्यमयूर्यै नमः ॐ आदिमध्यान्तवर्जितायै नमः ॐ कदम्बवनसम्पन्नायै नमः ॐ सर्पदोषविनाशिन्यै नमः ॐ सामगानप्रियायै नमः ॐ ध्येयायै नमः ॐ ध्यानसिद्धिभिवन्दितायै नमः ॐ ज्ञानमूर्त्यै नमः ॐ ज्ञानरूपायै नमः ॐ ज्ञानदायै नमः ॐ भयसंहारायै नमः ॐ तत्त्वज्ञानाय नमः ॐ तत्त्वरूपाय नमः ॐ तत्त्वमयै नमः ॐ आश्रितवन्यै नमः ॐ दीर्घायुर्विजयारोग्यपुत्रपौत्रप्रदायिन्यै नमः ॐ मन्दस्मितमुखाम्भोजायै नमः ॐ मङ्गलप्रदमङ्गलायै नमः ॐ वरदाभयमुद्राध्यायै नमः ॐ बालात्रिपुरसुन्दर्यै नमः इति श्रीबालाष्टोत्तरशतनामावळिसम्पूर्णम्